वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव शुभकार्येषु सर्वदा। नमः सर्वेभ्यः। अहमस्मि वसुमती रामचन्द्र। भार्गव प्रकाशनः बेङ्गलूरु एतया संस्थया विद्वान् बि वेङ्कटरामभट्टमहोदयस्य स्मरणार्थं तेन रचितानि काव्यानि अधिकृत्य गायनं वाचनम् उपन्यासमालिका च आयोज्यन्ते। अद्यतन उपन्यासकार्यक्रमः एतस्याः मालिकायाः द्वितीयं कुसुमम् अस्ति। अहम् एतस्मिन् शुभावसरे समस्त संस्कृताभिमानिभ्यः अत्र समागतेभ्यः सर्वेभ्यः अपि हार्दं स्वागतं व्याहरामि। अस्य कार्यक्रमस्य निर्विघ्नपरिसमाप्त्यर्थं प्रार्थनां विधातुम् अहं कुमारी महिमा कश्यप भगिनीं प्रार्थये। तदनन्तरं विद्वान् वेङ्कटरामभट्टमहोदयेन रचितस्य पुण्यकोटिकथा इत्यस्य गायनमपि करोतु इति प्रार्थये। इयं भगिनी हासनमण्डलस्य चन्नरायपट्टणस्य श्रीमती पूर्णिमा श्रीमान् मोहन इत्यनयोः दम्पत्योः पुत्री। एषा मैसूर् नेशनल् महाविद्यालये महाराणी नेशनल् महाविद्यालये सङ्गीतविषये अध्ययनं कृत्वा मैसूरु नगरे पदवीं प्राप्तवती। डॉक्टर सुकन्या प्रभाकर महोदयाय सविधे कर्नाटकशास्त्रीयसङ्गीतम् एवं डॉक्टर सनत्कुमार समयाजी महोदयात् गमकादीनं यथाक्रमम् अध्ययनं च कुर्वन्ती वर्तते। एषा अनेकान् प्रशस्तीन् अपि प्राप्तवती। साम्प्रतम् अहं महिमा कश्यप भगिनीं प्रार्थनां विधाय पुण्यकोटिकथायाः गायनम् अपि करोतु इति प्रार्थये। महिमा भगिनी। नमस्कार। गं गणपते नमस्ते गं गणपते नमस्ते गं गणपते नमस्ते गन्धानुलेप्त सर्वाङ्गयुतगं गणपते नमस्ते गन्धानुलेप्त सर्वाङ्गयुतगं गणपते गंगाधर सम्मोदित गंगाधर सम्मोदित गंगाजल अभिषेक गंगाधर सम्मोदित गंगाजल अभिषिक्त गांगेय रत्नाभरण भूषिता गांगेय रत्नाभरण भूषित गंधर्व गानासक्त सरिमपद मपद सनिपद दप मगरि सरिमपद मपद सनिपद दप पम मग गरि रे सा रे म पद म पद रे सनि पद द म पद सा पद सनि पद म पद म गरि सरि रे म प पद द सरि सरि म गरि सनि पद रे सनि प पद प म गरि गं गणपते नमस्ते गन्धानुलेप्त सर्वाङ्गयुतगं गणपते सिद्धयोगी वन्दित सिद्धिदायक सुविभवनुत सिद्धयोगी सुरमुनि वन्दित सिद्धिदायक सुविभवनुत सिद्धिकर श्री विद्यापालित शुद्धमति वर प्रदान
सिद्धिकर श्रीविद्यापालित शुद्धमति वर प्रदान रत भाद्रपद शुक्ल चतुर्थी महिता भाद्रपद शुक्ल चतुर्थी महित दूर्वांकिरागतोषित भाद्रपद शुक्ल चतुर्थी महित दूर्वांकिरागतोषित सरि म पद सनि पद दप प म ग रे रे स सा रे म पद रे सनि पद द म पद सा पद सनि पद म ग रे स रे रे म पद द सरि सरि म ग रे सनि पद रि सनि प पद प म ग रे गम गणपते नमस्ते गन्धानुलिप्त सर्वाङ्गयुतगं गणपते नमस्ते गं गणपते नमस्ते गं गणपते नमस्ते गं गणपते ಪುಣ್ಯಕೋಟಿ ಕಥೆ ಶುರು ಮಾಡಬಹುದಾ? धरणि मंडल मध्य देशे सरसतम कर्णाट देशे परिलसत् कालिंग नाम्नः चरितमेव महाद्भुतम् उदय एवोत्थाय सोऽयं मुदित एव निमज्जनद्याम् तदनु कुरुते तिलकमलिके तदनु चतुरतया शिखा सुरभिबालरसालमूले सरसमुरली वादयन्नथ परिषदं च गवां जुहावस सुरभिनामभिरन्तिकम् ये हि गङ्गे गौर्यैः प्रैः सरले तुङ्गभद्रे याहि मामेहि सरसं प्राहूतिवचः सही गोपहूतिवचो निशम्य प्रापुरन्ति कमस्य गावः ताः पुनर्दुदुहश्च कुम्भे सोऽपि पयसा पूर्यता सरसघासकृतेऽथ सर्वाः सुरयथो विपिनं ययुस्ता सरसतृणमय विपिनदेशं सरभसं चायन्ति विरचितं गोपेन ललितं शरणमेव प्राप्नुवन्ति सुरभयो मिलिताश्च नित्यं सरलहृदयास्ताननु घनतमे विपिने प्रदेशे घनतरो व्याघ्रोतिरुक्षो वनचरोद्भुत नामधेयो ध्वनि बुभुक्षुरभूननु सायमायान्तीषु धेनुषु सोऽयमाक्रम्याग्रतस्ता भाययंश्च जगर्जरूक्षं ताययुर्गाननुभयम् करतरक्षुकृतानुरोधात् सुरभयो भयकातरस्ता परितयेव हि कन्दिशीलिका शरणुमाययुराशु तनयमात्मन एव मनसा विनयिनं सञ्चिन्तयन्ति धनपयोधरधूर्णताङ्गीननु समायाति स्म सा तनयमधुना पाययाम्यहमनुनयेन च पुण्यकोटि तनय जीवादृतगतिः सा ध्वनि समायाति
धृतमुपेत्य तरक्षुरस्याः गतिनिरोधं विदधते तां कृतमयित्वधुना त्वया मे कृतवचाः स उवाच ताम् याहि मा त्वं नैव यायासोऽहमधुना मारयित्वा देहरक्षामात्मनो ननु साहसेन करोम्यये दारयासि रदैर्ज्वलन्ते दारुणैर्नखरैश्च कुक्षिं पारणां रुधिरेण झिलितैः भीरुकर्तुमिहोत्सहे सा निशम्यतरक्षुवचनं मानिनी किल पुण्यकोटि ध्यानमन्यदपास्य चित्ताद्दीनमुचेतं रिपुम् भ्रातरसि हि त्वं बुभुक्षु कातरो नाभूर्ममास्ति च जात एवं स च बुभुक्षुः कातरस्य च वर्तते जातमतिलघुपाययित्वा प्रीतिपूतपयो बुभुक्षुं कातरं लघु सान्त्वयित्वा भ्रातरं त्वां प्राप्नुयाम् अनुनयं मम मानयत्वं तनयमपि मे रक्ष भिक्षाम् अनुपदं करवाणि तेऽहं विनयवचनं मे शृणु सुसमये समुपास्थितासि रसवदशमनहं बुभुक्षुः वश इमां कुर्यां न चेत्त्वां कुशलिनी भृक्ष्येर्ननु सत्यमिति यत्तत् प्रसूर्मम सत्यमेव पिता च बन्धुः सत्यमत्र तु लङ्घयेद्यः प्रत्युपैति सनारका मारयित्वा भक्षयामि च चारुसुरभे त्वां तरक्षुः दारुणं यत्प्राह तत्त्वां दारकास्मि समागता क्षणमहं त्वां पाययित्वा तृणभुजं च पयो मदीयं रणरणितचित्ता प्रयामि च घृणितहृदया चित्रकम् मातरैहा किं म्रियेथा जातु याहि न तिष्ठ गोष्ठे जातमेनं मातृहीनं मा कुरुष्व जगाद्गही दूषयामि न चाश्रितं किल दोषि चिन्तामपि न कुर्यां भाषितं परिपालयाम्यहं एष निर्णय एव मे मातरः सहजाश्च सख्यो जातमेनं मा विहिंसत जातमात्मन एव गणयत जात एष तु वोस्तिः जातु याहि न वत्स दूरं मातरो मूढेन वस्ते दातु कोऽस्ति गिरौ तरक्षुः जातहर्ष इहावसा सावकाशमकुर्वती सा तावदेव विहाय शिशुकम् देवरिपुसमचित्रकायं पावनाब्जे व्याहतम् सरसमस्ति हि मम शरीरे तरसमपि रुधिरं च कामं गुरुबुभुक्षुरपि त्वमेवं परिनिषेव्य सुखी भव सत्यमेव च साधयन्ति सत्यसन्धा मामुपाग इत्युवाच्य मृगादनस्तां सत्यभङ्गो मास्तु ते मारयन्नहमाप्नुयां किं घोरतरदुरितं हि नूनं दारयिति मां ते प्रबोधो दारुणं मम पातकम् धीरतामबलं व्यसात्वं दारुणं मामप्युपाद धीर धीरा त्वमसि तन्मे चारुतरनीति प्रदा
इति जगादतरक्षुरपितां सुतवतीं दृढसत्यसन्धां मृति भयं च विहाय नैजां सुतमपास्य समागतां करुणया च शुचा तदानीं सरसमभवत् तस्य हृदयं सुरभिसत्यवचः प्रसूनैः सुरभितं च बभूवहि परिवृतामिह शोकभारात् पुरुषता तस्याप्यनश्यत् परमसाधुरभूतरक्षुः सुरभिवतमपुपास्यता सरलहृदयतया तरक्षुः दुरितबुद्धिमुपास्य धेनौ करुणया दृष्टिं प्रसार्य च दुरिनिपत्य ममारहि करुणया दृष्टिं प्रसार्य च दुरिनिपत्य ममारहि दुरिनिपत्य ममारहि अति सुंदरम अति सुंदरम सुमधुरं प्रार्थनां विहाय पुण्यकोटि वाचनमपि कृतवत्यै महिमा कश्यप भगिने अनन्तानन्त धन्यवादाः। धन्यवादः। अद्यतन कार्यक्रमस्य उपन्यासकारः विद्वान् राजशेखर केके महोदयः। अयं महोदयः श्रीमती रङ्गम्मा श्रीमान् कलिवीरय्य इत्यनयोः दम्पत्योः पुत्रः। सिद्धगंगा संस्कृत पाठशालायां BA BEd पदवीं विद्वत् पदवीं च प्राप्य अधुना कर्नाटक संस्कृत विश्वविद्यालये योजना सहायकः भूत्वा कार्यं कुर्वन् अस्ति। अपि च विद्वान् बि वेङ्कटराम भट्ट महोदयस्य समग्र साहित्यम् अधिकृत्य संशोधनं विद्वान् मल्लेपुरं G वेङ्कटेश महोदयस्य सविधे कुर्वन् अस्ति। साम्प्रतं भट्टवर्यस्य समग्र साहित्यम् इति विषये उपन्यासं दास्यति। विद्वान् राजशेखर महोदयाय स्वागतं गाहरामः। राजशेखर महोदय। नमस्कारः। सर्वेभ्यो नमस्कारः। भार्गव प्रकाशनं बेङ्गळूरु अस्य आश्रये अधुना द्वितीय कार्यक्रमे वयं स्मः। अस्माकं परमपूजनीयाः गुरुवर्यः विद्वान् बि वेङ्कटराम भट्ट महोदयम् अधिकृत्य अहं संशोधनं कुर्वन् अस्मि। समग्र साहित्यम् अधिकृत्य तस्य कर्नाटक संस्कृत साहित्य क्षेत्रे तेषां योगदानं कीदृशी अस्ति इति तद् संशोधनं कुर्वन् अस्मि। अस्य महोदयं समग्र साहित्यम् अधिकृत्य किञ्चित् वक्तुकामोऽस्मि। संस्कृत साहित्य क्षेत्रे कर्नाटकस्य योगदानं। संस्कृत साहित्य सेवा निरताः प्रतिभान्विताः अनेकाः कवयः इदानीन्तनकाले सन्ति। ते सर्वे अप्रकाशम् एव तिष्ठन्ति। प्रकाशं प्राप्तुं प्रयत्नमपि न कुर्वन्ति, परन्तु काव्यनैपुण्ये अग्रेसराः। तादृशेषु कविषु अन्यतमाः आचार्याः विद्वांसः श्री बम्बलापुर वेङ्कटरामभट्टवर्याः। वेङ्कटरामभट्टवर्यैः अनेके संस्कृतसाहित्यग्रन्थाः रचिताः। तेषु मोहनायनं, शङ्करचरितं, भामिनीमाधवम् इति एतानि महाकाव्यानि, सती महाश्वेत, सत्यविजयं, विश्वरूपदर्शनम् इत्यादीनि रूपकाणि, अङ्गसंवादः इति चम्पूग्रन्थः, शङ्करालोकः, भावतरङ्गिणी इत्यादीनि गद्यकाव्यानि। एते संस्कृतग्रन्थाः संस्कृतसाहित्यप्रपञ्च कृते महोदयस्य योगदानं द्योतयन्ति। एवम् अनेन महोदयेन 35 स्तोत्राणि, अनेकानि भावगीतानि, बालगीतानि अपि रचितानि। मंकुतिम्मनकग्ग इति कन्नडकाव्यस्य अनुवादः संस्कृतभाषया मन्दतिम्मसमस्या इति नाम्ना कृतः वर्तते। एवं रीत्या वेङ्कटरामभट्टवर्यस्य साहित्यकृशं द्रष्टुं शक्नुमः। वेङ्कटरामभट्टमहोदयस्य बाल्यं। वेङ्कटरामभट्टमहोदयस्य जननं चिक्कमंगलूरु जिल्लायाः कोप्प इति मण्डलस्य बम्मलापुरम् इति ग्रामे
पंचदशाधिक 900 वर्षे जनवरी मासस्य प्रथमदिनाङ्के अभवत्। वेङ्कटरामभट्टमहोदयस्य पितरौ सावित्रम्म रामकृष्णभट्टौ आस्ताम्। श्री वेङ्कटरामभट्टः बाल्ये एव कष्टपरिस्थितिम् अनुभूय प्रतिभापूर्ण पाण्डित्यं स्वपरिश्रमेण अर्जयत्। अल्पाहारी गृहत्यागी पंचविद्यार्थी लक्षणम्। वेङ्कटरामभट्टमहोदयस्य अध्ययनं बाल्ये एव तस्य पितृमरणेन सन्ततः आसीत्। सम्यक् मार्गदर्शकस्य अभावात् सः तस्य 13 वयसि विद्याभ्यासं शृङ्गगिर्यां प्रारभत। 28,901 वर्षतः 32,901 वर्षपर्यन्तं शृङ्गेरी संस्कृत महापाठशालायां संस्कृतं, नाटकं, काव्यं, यजुर्वेदस्य च अध्ययनं कृतवान्। सदाचार संपन्नः, श्रोत्रियः, ब्रह्मनिष्ठः श्री बी वेङ्कटरामभट्टः आदर्शमये अनुशासनबद्धे तस्य जीवने सुखाधिक्यं नासीत्। तस्य मनसि कथञ्चित् अहं पंडितो भवेयम् इति दृढेच्छा आसीत्। तत्रापि साहित्यविषये विद्वत्पदवीं प्राप्तव्यम् इति तावत् भ्रमिलाषा आसीत्। यजुर्वेदस्य तलस्पर्शाध्ययनं कृत्वा अधिकाध्ययनाय मैसूरुनगरं प्रति पद्भ्याम् एव अगच्छत् सः। तत्र सप्ताहान्नेन भिक्षान्नेन च स्वजीवनं व्यापयत्। परिश्रमेण विद्याभ्यासं कृत्वा मैसूरु संस्कृत महाविद्यालये अलङ्कारशास्त्रे अत्यधिकाङ्कान् प्राप्य विद्वत्पदवीम् अलभत। 33,901 वर्षे मैसूरु संस्कृत पाठशालायां ज्योतिष्यशास्त्रस्य अध्ययनं कृतवान्। अलङ्कारशास्त्रे विद्वद् उपाधिं प्राप्तवान्। आशुकविरिति ख्यातनामः सः तत्समये एव आशुकवितां विरच्य जनानां गौरवं सम्मानं च लब्ध धीमान् आसीत्। आदर्श संस्कृत विद्यार्थी कथं स्यात् इति विषये सः सर्वदा एकं संस्कृत श्लोकम् उदाहरत्, यथा तस्य पालनमपि अकरोत्। सः सुभाषित श्लोकः तावत् काकचेष्टा बकध्यानं श्वाननिद्रा तथैव च अल्पाहारी गृहत्यागी पंचविद्यार्थी लक्षणम् इति। वी भट्टः सप्ताहान्नेन भिक्षान्नेन वा उदरपोषणं कुर्वन्नपि धैर्येण साधनां कृत्वा विद्वत् पदवीम् अलभत। एतादृश कष्टपरिस्थितिषु तस्य अचल दैवभक्ति विद्यादिदेवी शारदायाः अनुग्रहः च तं सदा अरक्ष्यताम्। अगाध कविता पाण्डित्यं तस्य दैवदत्त वरप्रसादः एव स्यात्। अस्याः प्रतिभायाः परीक्षणम् अगत्यं कर्तव्यमिति काव्यं विरच्य प्रदर्श्य मौल्यमापकानामपि चाकितवान् अकारयत्। यदा केचन तस्य उन्नतस्तरकाव्यानि संशयदृष्ट्या अपश्यत् तदा नान्यगत्या तस्य पुस्तकस्य आकृतिं 700 श्लोकात् 200 श्लोकम् अपक्षीय पुनः प्रस्तूयते। तदा मैसूरु महाराजः तत् श्रेष्ठ पुस्तकस्य कृते सुवर्णपदक पुरस्कारं दत्वा स्तुतिम् अकरोत्। धनस्य अनिवार्यतया भीवी मठ्ठमहोदयः सुवर्णपदकापेक्षया धनं दातुं प्रार्थितवान्। तद्धनम् एव तस्य शिरोमणि परीक्षा व्ययार्थं सदुपयोगं कृतवान्। बीवी भट्टस्य काव्यज्ञानं काव्यरचनाभिलाषा अस्माकं साहित्यकृषिकार्येषु प्रेरयति। इतोपि अधिकम् अध्येतव्यम् इति अस्य ज्ञानदाहः कन्नड हिंदी भाषाध्ययने प्रेरयित्वा त्रिभाषा पण्डितमकरोत्। कन्नड हिंदी भाषासु अपि पदवीं प्राप्तवान् असौ आचार्यः। ज्ञानप्रतिभयोः मेलनात् काव्यं स्फुरति। काव्यं कवेः हृदयस्य सन्तोषाभिव्यक्तिरूपमस्ति। वेङ्कटरामभट्टमहोदयस्य सेवा। वेङ्कटरामभट्टमहोदयः 47,901 वर्षे शिरालकोप्प पुरसभा प्रौढशालायां
संस्कृताध्यापकत्वेन नियुक्तिः अभवत्। 51,अधिक-900-1सहस्रतमे वर्षे कन्नड पंडित पदव्याम् उत्तीर्णः अभवत्। 61,900-1सहस्रतमे वर्षे हिंदी रत्न परीक्षायाम् उत्तीर्णः अभवत्। शिराळकोप्प पुरसभा प्रौढशालातः स्वरभ प्रौढशालायां प्रति स्थानान्तरणम् अभवत्। तत्र कन्नड भाषाध्यापकः भूत्वा सेवां कृतवान्। 30 वर्षाणि यावत् सर्वकारद्वारेण अध्यापकवृत्तिं कृतवान् आसीत्। ब्राह्मी मुहूर्ते तस्य दिनचर्यस्य आरम्भः भवति स्म। सः तदा अध्ययनशीलः नित्यकर्मानुष्ठानः च आसीत्। निद्रा दोष परिहारार्थं सः एकस्मिन्नेव पादे स्थित्वा तपस्वीव अध्ययनशीलः अभवत्। क्रियमाणानि सर्वाणि कार्याणि भगवतः सेवा इति मत्वा निष्ठातत्पराभ्यां सः कालक्रमेण पंडितो अभूत्। प्रतिपद विशेषम् अवलोक्य सः तस्य शब्दसम्पदः वृद्धिम् अकरोत्। काव्यरचनायै किं किं साधनं ज्ञानसम्पद्वा अपेक्ष्यते तत् संगृह्य निरन्तरं तेषां प्रयोगं करोति स्म। तस्य सर्वकाव्यलक्षणानुगताः कृतयः सहृदयेषु रोमाञ्चनं जनयन्ति। 14 संवत्सरात्मक सेवायाः पश्चात् शिराळकुप्पतः सोरब सर्वकारिक प्रौढशालां प्रति कन्नडाध्यापकत्वेन अस्य स्थानान्तरम् अभवत्। तत्र शिक्षकवृत्त्या सह साहित्यसेवामपि उत्तमरीत्या अग्रे नीतवान्। गृहेऽपि सः सदा प्रसन्नवदनः आसीत्। सदा दैवी शोभा स्मितं च तस्य वदने राराजयति स्म। अस्य दिनचर्यां तथा कृतीनां काव्यानां च अवलोकनेन श्री बी वेंकटराम भट्ट महोदयः अनवरतं दैवचिन्तने एव तत्परः आसीत् इति स्पष्टोऽयं विषयः। देवनाम्नाम् अर्थः स्पष्टीकरणं तत्सम्बन्ध पुराणकथानां विवरणं च तस्य जिह्वाग्रे एव आसन्। विद्वान् श्री बी वेंकटराम भट्टः श्री सिद्धगंगा मठस्य कन्नड पंडित महाविद्यालये ज्येष्ठ संस्कृत प्राध्यापकत्वेन 5 वर्षाणि सेवां कृतवान्। विद्वत् जनप्रेमी डॉक्टर श्री श्री शिवकुमार महास्वामिनः सिद्धगंगा मठे वासव्यवस्थाम् अकल्पयत्। वेंकटरामभट्टः सिद्धगंगा मठस्य शिवकुमार महास्वामिनः च विषये अपार भक्ति गौरवयुतः आसीत्। तस्य कृतयः सिद्धगंगांबिका त्यागमूर्तिः इत्यादयः पद्यावल्यः एव तस्य भक्तिभावस्य साक्षिणः सन्ति। श्री बी बी भट्टः प्रतिभासम्पन्नः कन्नड संस्कृतोपय भाषाकविः। 20 शतकस्य प्रसिद्ध कविषु प्रियतम रचना कन्नडस्य षट्पदी छन्दसि संस्कृत पद्य रचना तु अस्य प्रयोगशीलतायाः साक्षी। वृत्ति प्रवृत्त्योः परस्पर पूरकत्वेन मम निज संतृप्तिरिति वाक्यं सः सदा वदति स्म। वृत्त्या अध्यापकस्य प्रवृत्त्या कवेः तस्य जीवनं कदापि नीरसं नाभवत्। साधुरिव निर्लिप्त इव संतृप्त इव निर्मल मनसः व्यक्तिः श्री बी वेंकटराम भट्टः जीवन सार्थकतां लेभे। प्रकाशन यदा सः अध्यापकः आसीत् तदा तस्य शिष्यवात्सल्यमपि आसीत्। विद्यार्थिनां मनः स्थितिं ज्ञात्वा तेषां यथा अवगमनं स्यात् तथा एव पाठयति स्म। विशेष पाठ प्रवचनानि पवित्र कार्याणि इति अस्य अभिप्रायः। सः विद्यार्थिनां कृते पितेव गुरुरिव मार्गदर्शकेव भाति स्म। हास्यलेपनयुक्तस्य तस्य पाठस्य श्रवणस्य अनुभवः एव विशेषः आसीत्। सप्तान्नेन भिक्षान्नेन विद्याभ्यासं कृतवान् सः एतादृश कष्टम् अद्यतन विद्यार्थिनां कृते न भवतु इति मत्वा स्वगृहमेव गुरुकुलरूपेण परिवर्त्य विद्यार्थिनां कृते आशय शनादि दत्वा पालयति स्म।
अल्पया जीविकया जीवनं यापयन्नपि विद्यार्थिनां कृते अधिकतया विद्यादानम् अन्नदानमपि कृतवान्। सः विद्यायाः विक्रयणं न कृतवान् कदापि। एकमात्र जीविकया मासिक आदायेन जीवन निर्वहणमेव कठिनं चेदपि ये गृहं प्रति विद्याभ्यासार्थम् आगच्छन्ति तादृश बालेभ्यः प्रतिफलापेक्षां विना प्रीत्या विद्यादानम् अकुर्वन् श्री बी वेंकटरामभट्ट महोदयाः। सः विद्यार्थिनः संस्कृत हिंदी परिषत् परीक्षार्थं सज्जीकृत्य आर्थिक संकष्टानुभविनः विद्यार्थिनः परीक्षाशुल्कं स्वयमेव अपूरयन्। अनेकवारं पुस्तकानि उचितरूपेण अयच्छन्। ये विद्यार्थिनः गृहे आसन् तेषां कृते भाषापाठेन सह भगवद्गीतामपि अपाठयत् डी वी भट्ट महोदयः। एतेषां समेषां कार्यकलापानां मध्ये श्री बी वेंकटरामभट्ट महोदयस्य काव्यरचना तु अहर्निशं प्रचलति स्म। बालानां सुखबोधाय भगवद्गीतां कन्नड संस्कृत भाषयोः नाटकरूपेण विरच्य तन्नाटकाभिनयनम् अभिनय प्रोत्साहं बालं सज्जीकृत्य अनेक ನೀವು ಹೌದು ನೀವು ಹೊರಟ್ಬಿಟ್ಟಿದ್ದೀರಿ ಇಷ್ಟೊತ್ತಿಗೆ ನೋಡಿದೆ ನಾನು ಆಮೇಲೆ ಒಂದ್ಸಲ ಮಾತಾಡ್ಸೋಣ ಅಂತ ಅನ್ಕೊಂಡಿದ್ದೆ प्रदर्शनम् अकारयत्। नाटकाभिनयार्थं या कृपया भवान् अन्म्यूट् करोतु। अन्म्यूट् कृत्वा आम् सम्यक्। क्षम्यताम्। इदानीं श्रूयते खलु? आम् आम् कृपया। अस्तु भगिनि। एतेषां समेषां कार्यकलापानां मध्ये श्री बी वेंकटरामभट्ट महोदयस्य काव्यरचना तु अहर्निशं प्रचलति स्म। बालानां सुखबोधाय भगवद्गीतां कन्नड संस्कृत भाषयोः नाटकरूपेण विरच्य तन्नाटकाभिनय प्रोत्साहं बालं सज्जीकृत्य अनेक स्थानेषु तन्नाटकस्य प्रदर्शनम् अकारयत्। नाटकाभिनयार्थं यानि वस्त्राणि आभरणानि अपेक्षितानि तानि न्यूनव्ययेन स्वयमेव विन्यासं कृत्वा अभिनेतॄणाम् उत्साहं वर्धयित्वा तेषां सृजनशीलतायाः अन्वेषणे प्रयत्नम् अकरोत्। अतिघोरकष्टसमये अवमानितसमयेऽपि तेन पाठितानि स्थितप्रज्ञलक्षणानि विद्यार्थिनां रक्षावलयमिव रक्षति स्म। भास्करभट्टः वेंकटरामभट्टस्य सहपाठी आसीत्। बी वेंकटरामभट्टः सर्वदा भीमनकोणे ग्रामे स्थितः भास्करभट्टेन सह वार्तालापार्थं सदा गच्छति स्म। भास्करभट्टः अपि बी वेंकटरामभट्टस्य विषये स्नेहाधारभावयुतः आसीत्। तौ अनेक घटिका पर्यन्तं काव्यशास्त्र परामर्शन् अकुरुताम्। पुष्पदन्त विरचितस्य शिवमहिमा स्तोत्रस्य बोधन समये वी वेंकटरामभट्टः इदं स्तोत्रं न केवलं शिवपरम् अपितु विष्णुपरमपि सूचितवान्। तत् श्रुत्वा भास्करभट्टः आनन्दितः अभवत्। सर्वकारीय रीत्या यदा श्री बी वेंकटरामभट्ट महोदयः निवृत्तः आसीत् तदा गृहे स्थितछात्राणां विद्याभ्यासः न समाप्तः आसीत्। संसार निर्वहणार्थं निवृत्त्यनन्तरमपि तस्य कृते उद्योगस्य अनिवार्यता आसीत्। निवृत्त्यनन्तरमपि तस्य विज्ञापनं परिगण्य तेषाम् अपार विद्वत्सम्पदं ज्ञात्वा सिद्धगंगायां मठाधीशः श्री श्री शिवकुमार महास्वामिनः आपद्रक्षकमिव स्वसंस्कृत विद्यालये अध्यापकत्वेन नियोजितवन्तः। श्री बी वेंकटरामभट्ट महोदयः छन्दोबद्धाः व्याकरणदोषशून्याः कविताः सरागतया अरचयत्। एषः तस्य जीवनस्य अधिकांश समयं साहित्यस्य कृषौ एव व्यापयत्।
सः सदा काव्यरचनायामेव निमग्नः आसीत्। वेङ्कटरामभट्टः बालग्रहरोगकारणेन कम्पमान दक्षिण हस्तस्य कृते वामाङ्गुष्ट्या आधारं दत्वा आरात्रिं लिखति स्म। मनसि सदाकालं काव्यरचना प्रचलति स्म। संस्कृत कन्नड भाषयोः एतेन कृत व्याकरण पुस्तकं तु सुलभं सुललितं च काठिन्यविषयं व्याकरणमपि सुलभं कृत्वा सर्वैः सुखम् अवबोध विषयकरणं तस्य बोधना चातुर्यस्य साक्षी भवति। सुकविः श्रेष्ठते कृत्वा रमते यत्र भारती रसभाव गुणीभूतैः अलङ्कारैः गुणोदयैः। भारती नाम शारदा अथवा सरस्वती यत्र रमति वसति वा तादृश श्रेष्ठ कृतिकर्म ब्रह्म इव कविरिति ख्यातः भवति। रसभाव गुणीभूत अलङ्कारैः कृतिं रचयितुं समर्थः सः कविः। एतादृश गुणगणशोभितः महान् संस्कृत कविः श्री बी वेङ्कटरामभट्टः पत्रैः पिहितं फलमिव प्रसिद्धिं विना संस्कृत कन्नड भाषायाः निरर्गल भाषी काव्यकर्ता इति ख्यातनामा आसीत्। श्री बी वेङ्कटरामभट्टस्य संस्कृत काव्य रचना प्रयत्नं छन्दोनुगुण पद्य रचना तदपि स्वाभाविकं तथा सुकरम् एव। सः कन्नड साहित्य प्रपञ्चेपि कृतभूरि परिश्रमः नूतन पथा आविष्कर्ता च आसीत्। कन्नड भाषायाः भामिनी छन्दः सः स्वायत्तीकृतवान्। तस्यां छन्दसि संस्कृत काव्य रचना इति साहसं च अकरोत्। श्री बी वेङ्कटरामभट्टः एतत् साहसं किमर्थम् इत्युक्ते कन्नड छन्दो नियमानुसारं द्वितीयाक्षराणाम् अनुप्रासः स्यात्। संस्कृते अस्य नियम निर्बन्धः नास्ति। कन्नड भाषायाः इदं वैशिष्ट्यं संस्कृतं प्रति आनयनं क्लिष्टम्। एतत् कृतं श्री बी वेङ्कटरामभट्ट महोदयैः। क्षीरमम्बु दिशेति कृष्णे चारुवासे सति रुदत्यथ वारयितुमाहेति कृष्णं गोपिका जननी भीरु भीरुर्भवसि बालक मा रुदहि रजनी भवत्यथ क्षीरमाशु ददानि तावान् मत्वा रसस्वरुषा। अत्र प्रतिपदि रा इति द्वितीयाक्षरप्रासो वर्तते। एवं सर्वेषु पद्येषु द्वितीयाक्षरप्रासं संरक्ष्य प्रपदगुणं च एवमेव रक्षयित्वा लेखनं तु असामान्य प्रतिभा। कन्नड भाषायां भामिनी पद्य रचनायां पद्यांशस्य इति नियमो नास्ति। पादान्ते अन्तिमपदे पदस्य प्रथमाक्षरम् अन्यानि अक्षराणि द्वितीये पादे भवितुं शक्यन्ते। उदाहरणार्थं कुमारव्यासस्य पद्यमेकं पश्यामः। केळु जनमेजय धरित्रीपाल कुंतिय नंदनರು ತಮ್ಮಾಳೊಡನೆ ಏಳಿದನು ಸೌಭದ್ರಾದಿ ತನಯರಿಗೆ ಬಾಳಕಿಯ ಬೇಳೆಂಬುವನು ಜೂಜಾಳಿಗಳ ಜಜ್ಜಾರತನವನು ಕೇಳಿ ಬೈದುದು ಸೇನೆ ಕತಿಯಲಿ ಖಳ ಚತುಷ್ಟಯವ। अत्र द्वितीयपादस्य अन्ते ता इति तम्म पदं विभज्य तृतीयपादे अग्रे सरति। चतुर्थपादेपि जूजाली इति पदस्य कश्चन भागः अपि पञ्चमपङ्क्तौ अग्रे सरति। कन्नड काव्येषु एतद् क्षम्यमपि न अपितु सुन्दरमपि। परं संस्कृते एवं कर्तुं न संसारे कष्टाधिक्ये सत्यपि वेङ्कटरामभट्टः परमशान्तचित्तयुतः आसीत्। यत्र प्रामाणिक परिश्रमः तत्र परमशान्तिः रमते। तथा अगाधेन ज्ञानभण्डागारेण वेङ्कटरामभट्टः मौनेन काव्यरचनाम् अकरोत्।
एतत्तु विरलमेव यस्तु प्रियवान् पुरुषः सः विद्वान् कृतख्यातो ज्ञाताः एव विद्वांसः देवर्त्मनि गिरौ देव्याः शास्त्रञ्च कविकर्म च प्रज्ञोपज्ञं तयोराद्यं प्रतिबोद्भव मन्तिमम् वाग्देव्याः द्वौ मार्गोस्तः प्रथमं शास्त्रमार्गः अपरं काव्यमार्गः अत्र प्रथमं तु बुद्ध्या साधनीयं द्वितीयं प्रतिभाया जनितं मार्गद्वयमपि साधितवान् प्रातस्मरणीयः वेङ्कटरामभट्टवर्याः भर्तृहरेः वचनानुसारं सत्पुरुषसङ्गः परमपुण्यप्रदः भवतीति जाड्यं धियो हरति सिञ्चति वाचि सत्यं मनोन्नतिं दिशति पापमपाकरोति चेतः प्रसादयति दिक्षु तनोति कीर्तिं सत्संगतिः कथयः किं न करोति पुंसां सत्पुरुषस्य संगः बुद्धेः जडत्वं निवारयति वाचः सत्यतां गौरवं मनसः संतोषं च वर्धयति पापं दूरीकरोति कीर्तिं प्रसारयति एवं विद्यार्थिनां जीवने वेङ्कटरामभट्टस्य प्रभावः अभवत् नरत्वं दुर्लभं लोके विद्या तत्र च दुर्लभा कवित्वं दुर्लभं तत्र शक्तिः तत्र च दुर्लभाः 84 लक्ष जीवराशिषु पुण्यवशेन कदाचित् मनुष्यरूप जन्म प्राप्तिः एव दुर्लभा मनुष्य जन्मः प्राप्यपि ज्ञानीव जीवनं यापनं तु दुर्लभं ज्ञानी चेदपि कवित्वं तत्र दुर्लभं यत्किमपि लिखित्वा कथचित् कविरिति ख्यातनाम सुलभं परं निजकविः शक्तिकविः तत्र दुर्लभः अग्निपुराणोक्त वचनं विद्वत् तल्लजस्य वेङ्कटरामभट्टस्य कृते सम्यक्तया अन्वेति इतोपि किञ्चित् वक्तव्यं चेत् शक्तस्य शक्तिरुत्पद्यते इति वचनानुसारं वेङ्कटरामभट्टः शक्तिकविः आसीत् तस्मिन् भावत्रयी कारत्रयी अथवा उन्मेषलोक्येव उभय प्रतिभाविशेषः आसीत् एकस्याः भाषायाः अन्य भाषायाम् अनुवादः तत्रापि तदेव भावरक्षणं तु कष्टसाध्यं कार्यं तादृश प्रतिमा कार्यं कृत्वा वेङ्कटरामभट्टः उभयभाषा प्रवीणः इति नामानुभव जनितं कृतवान् सः संस्कृते डी.वी. गुण्डप्प महोदयस्य मंकुतिम्मन कग्ग इति कन्नड भाषायाः पद्यं संस्कृते भाषान्तरं कृतवान् ಒಂದೇ ಗಗನವ ಕಾಣುತ್ತೊಂದೇ ನೆಲವನು ತುಳಿಯುತ್ತೊಂದೇ ಧಾನ್ಯವನ್ನು ಉಣ್ಣುತ್ತೊಂದೇ ನೀರ್ಗುಡಿದು ಒಂದೇ ಗಾಳಿಯ ನುಸುರುವ ನರಜಾತಿಯೊಳಗೆಂತು ಬಂದಿದೆ ವೈಷಮ್ಯ ಮಂಕುತಿಮ್ಮ ಅಸ್ಯ ಅನುವಾದಂ वेङ्कटरामभट्टः सुन्दरतया एवं कृतवान् अस्ति तस्य अनुवादम् एवमस्ति पश्यन्त एकमेव खं धरणिं स्पश्यन्तो भुक्त्वान्नमम्ब पवनं च समत्वबुद्ध्या मर्त्या समा इति सुखे शुचि वा किमेते वैषम्य भाज इति वेद्मिना चैव अचैव मूढः अत्र खं पदम् आकाशार्थं धरणिं पदं भूमेः स्वरूपम् अस्माकम् अम्बा इव विद्यमानं जलम् अम्बुरिति विवरणं दत्तस्य वेङ्कटरामभट्टस्य कविता प्रौढिमायाम् अभिमानरहितः नरः कः तदपि भामिनी माधवे तस्य कौशकं दृष्ट्वा सर्वे मन्त्रमुग्धाः भविष्यन्ति उदाहरणार्थं बालका इव सोर्बकोपि विलोल हृदयो रुदति जननीं चालयति नवनीतममृतं याचते च दधिः बालसहजालापकैरपि बालिका मुग्धाश्च रुद्धा लीलया मोहयति बहुधा चेष्टति स्वपिति एवं सरस सुंदर चिंताकर्षक पद्यानि पठितॄणां चित्तमाकर्षयन्ति कन्नड पद्यानां संस्कृतानुवादं कृत्वा सर्वेषां मनसि चितस्थायि रूपेण वसति वेङ्कटरामभट्टः पार्थिव शरीरे दृष्ट्या
अदृश्योऽपि एषः तस्य काव्यशरीरेण रसिकाणां मनसि सदा जीवति। अनेन रचितानि कन्नड संस्कृत देशभक्तिगीतानि वी वेंकटरामभट्टस्य देशाभिमानं स्पष्टतया दर्शयति। गांधीजी महोदयस्योपरि अस्य भक्तिः आसीमाभिमानं च मोहनायनं कृतौ स्पष्टतया भातः। गांधीजी महोदयस्य अत्यानन्तरं सशल्यान्तःकरणः वी भट्ट महोदयः पादरक्षा धारणमेव त्यजामि इति शपथं कृत्वा आजीवनपर्यन्तं तस्य पालनम् अकरोत्। तत्काले कर्मठ ब्रह्मण सदृशं जात्याभिमानम् अस्मिन् महात्मनि नासीत्। वीरशैवैः त्रिमतस्थ ब्राह्मणैः च सह आत्मीय स्नेहभावम् आसीदस्य। श्री शंकरस्य तत्वाराधनेन सह बसवण्ण अक्कमहादेवी रचित वचनानि संस्कृते अनुद्य सर्वमत समत्वं दर्शितवान्। सः तारतम्य रहितेन सर्वेषां कृते पाठनासक्त्या पाठयति स्म। वयम् एवं महन्तं तस्य कृतिषु सः अजरामरः अस्ति। एवम् एकः विद्वान् आसीत्। अस्य कृतीनाम् अन्यताम् इत्यादि विषयं ज्ञापितुम् अस्य कृतीनां संपादनमिति महत् कार्यकरणं तु आवश्यकमेव। श्री वेंकटराम भट्ट महोदयस्य शक्तिः तस्य अचला दैवभक्तिः। भक्त्या तेन रचिताः अनेकाः कृतयः विश्वस्य अनेक दैवी तरंगान् स्वस्मिन् आकर्षयन्ति इति न दोषोक्तिः। शरीरं जर्जरितं चेदपि तस्य काव्य रचना उत्साहः न्यून। अनेक काव्यानि भक्तिरसपूर्णानि एव सन्ति। सः काव्य रचनाम् आस्वादयति। क्षम्यताम्। दैव समर्पणाय योग्याः समर्पकाः दोषरहिताः कृतयः तस्य भाण्डागारे सन्ति। यस्य त्रिभाषा पाण्डित्यं काव्यरचनायां नूतन प्रयोगाः सर्वे अपरूपाः गुणाः सन्ति। इदानीं सर्वत्र सरल संस्कृत संभाषण शिबिराणि न आसन् तद्दिने। तादृश समये कथं पंडितानां भाषां संस्कृतं सरलतया सर्वेभ्यः बोधितुं शक्यं तादृश कल्पना तेषां मनसि आसीत्। एतद् विषयम् अयं श्लोकः साक्षीकरोति। श्वानः चतुष्पादः द्वे चक्षुः सूक्ष्मनासिकः द्वे श्रोत्रे अमेद्यं भक्ष्यं पचपच शब्दम् ओं श्वानं कुर्कुरेय स्वाहा। एतत् श्वान विषयक पद्यम्। इदानीं लेखनस्य अनेक सौकर्याणि लभ्यन्ते, परं श्री बी वेंकटराम भट्टस्य तादृशानुकूलता साधनानि च नासन्। जरात्तस्य दक्षिण हस्तक कंपनं वाम हस्ताधारं दत्वा कष्टतया लिखति स्म। यदा दक्षिण हस्तेन लिखति तदा वामाङ्गुलीः पुस्तकस्य उपरि गुरुत्वं दत्वा वामाङ्गुष्ट्या लेखनिस्थितापिद दक्षिण हस्तस्य कृते आधारं दत्वा लिखति स्म। मंकुतिम्मन कग्ग इति ग्रन्थस्य सरलया शैल्या मंदतिम्म समस्या इति नाम्ना सः बहु सुन्दरतया वेंकटराम भट्ट महोदयः अनुवादम् अकरोत्। प्रतिभायाः लक्षणम् अभिनवगुप्तेन इत्थं कृतं। प्रतिभा अपूर्व वस्तु निर्माणक्षमा प्रज्ञा तस्य विशेषो रसावैशेष सौन्दर्यं काव्य निर्माण क्षमत्वम्। पंडितराज
जगन्नाथेन तु काव्यस्य कारणं कविगता केवल प्रतिभा इति स्वीकृतम्। एतस्मै काव्यरचना प्रतिभा जन्मसिद्धिः आसीत्। महोदयाः कन्नड पंडित परीक्षायामपि उत्तीर्णः अभवत्। कन्नड भाषायां सम्पादितं पाण्डित्यं संस्कृत साहित्य सृष्टेः सृजनशील प्रतिभा संपादन मार्गः जातः। कन्नड मात्रा छन्दः बहु इष्टतमम् आसीत्। तत्रापि भामिनी षट्पदिः इतोपि हृदयङ्गमा अभवत्। भामिनी षट्पदीम् उपयुज्य संस्कृतेः काव्यसृष्टिः कृतवान्। एतादृश प्रयोगं संस्कृत साहित्य क्षेत्रे केऽपि न कृतवन्तः। एतत् कार्यं वेंकटराम भट्ट गुरुवर्याः कृतवन्तः सन्ति। अपारे काव्य संसारे कविरेक प्रजापतिः यथास्मै रोचते विश्वं तदेदं परिवर्तते। एवं श्लोकोक्तरीत्या विद्वांसः श्री बी वेंकटराम भट्ट गुरुवर्याः आधुनिक संस्कृत साहित्ये प्रजापतिरिव सन्ति। आचार्य मम्मटेन स्वकाव्य शास्त्रीय ग्रन्थे काव्य प्रकाशे काव्य प्रयोजनं लिखितं। यथा काव्यं यशसे अर्थकृते व्यवहार विदे शिवेतरक्षतये सद्य परनिवृत्तये कान्ता संहित योग योपदेश युजे इति। अयं महोदयः केनापि प्रतिफला अपेक्षया विना काव्यं रचितवान्। संस्कृत साहित्य क्षेत्रे तस्य योगदानं महदस्ति इति उक्त्वा मम वाक् व्यापरात् विरमामि। धन्यवादः। नमस्कारः। अनन्तानन्त धन्यवादः महोदय। नमस्कारः भगिनी। नमस्कारः। अधुना वयं अद्यतनकार्यक्रमस्य अन्तिमभागे स्मः। इदानीं धन्यवादसमर्पणम्। विद्वान् राजशेखर महोदयः विद्वान् बी वेंकटराम भट्ट महोदयस्य समग्र साहित्यम् इति विषये बहु सम्यक् उपन्यासं दत्तवान्। अहं राजशेखर महोदयाय कृतज्ञतां समर्पयामि। प्रार्थनां विधाय पुण्यकोटि वाचनां च कृतवत्यै महिमा कश्यप भगिन्यै पुनरेकवारं धन्यवादान् समर्पयामि। अत्र आगतेभ्यः सर्वेभ्यः हार्दान् धन्यवादान् समर्पयामि। अद्य एका प्रकटना अस्ति। भार्गवप्रकाशनस्य पक्षतः विद्वान् बी वेंकटराम भट्ट महोदयस्य स्मरणार्थं तेन कृतानि काव्यानि अधिकृत्य आयोजितायाः उपन्यासमालिकायाः विषयं वयं जानीमः एव। तस्याः मालिकायाः अग्रिम उपन्यासं सेप्टेम्बर् मासस्य 26तमे दिनाङ्के भविष्यति। विद्वान् कडब सुब्रह्मण्य वर्यः श्रीमती भाग्यलक्ष्मी महोदया एतौ दम्पती विद्वान् बी वेंकटराम भट्ट महोदयेन रचितं भामिनी गणेशस्तुति इति काव्यम् अधिकृत्य वाचनं व्याख्यानं च दास्यतः। भवन्तः कृपया भागं गूढ्य प्रोत्साहनं ददतु इति प्रार्थये। अधुना वयं विरमामः। सर्वेभ्यो नमः। नमस्कारः।